नमस्ते महोदय। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन भूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। विहान् राम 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 सर। मासद्वयसि यत्खयो मासाद्वयसि यत्खञौ This is पञ्चमाध्याये मासाद्वयसि यत्खयो मासाद्वयसि यत्खञौ द्विगोर्यप् द्विगोर्यप् षण्मासाण्यच्च षण्मासाण्यच्च अवयसि ठंश्च अवयसि ठंश्च सभायाः खः समायाः खः समा इति अस्ति वा समायाः खः समायाः खः द्विगोर्वा द्विगोर्वा रात्र्यः रात्र्यः संवत्सराच्च संवत्सराच्च वर्षाल्लुक् वर्षाल्लुक् चित्तवति नित्यम् षष्टिकाः षष्टिरात्रेण पच्यन्ते वत्सरान्तात् छन्दसि सम्परिपूर्वात् खच तेन परिजय्य लभ्यकार्यसुकरम् तदस्य ब्रह्मचर्यम् तस्य च दक्षिणा यज्ञाख्येभ्यः तत्र च दीयते कार्यं भववत् व्युष्टादिभ्योऽण् तेन यथा कथा च हस्ताभ्यान्नयतौ सम्पादिनि कर्मवेषाद्यत् तस्मै प्रभवति सन्तापादिभ्यः योगाद्यच्च कर्मण उकै समयस्तदस्य प्राप्तम् ऋतोरण् छन्दसि घस्
कालाद्यत् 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 प्रकृष्टे ठञ् प्रकृष्टे ठञ् प्रकृष्टे ठञ् प्रयोजनं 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 विशाखा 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 आषाढात् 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 अण्मन्थदण्डयोः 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 अनुप्रवचनादिभ्यः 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 छः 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 समापनात् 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 सपूर्वपदात् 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 ऐकागारिकट् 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 चौरे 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 आकालिकट् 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 आद्यन्तवचने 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 तेन तुल्यं तेन तुल्यं तेन तुल्यं क्रिया चेद्वतिः क्रिया चेद्वतिः क्रिया चेद्वतिः तत्र तस्यैव तत्र तस्यैव तत्र तस्यैव तदर्हम् तदर्हं तदर्हम् उपसर्गात् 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 छन्दसि धात्वर्थे छन्दसि धात्वर्थे छन्दसि धात्वर्थे तस्य भावस्त्वतलौ तस्य भावस्त्वतलौ तस्य भावस्त्वतलौ आचत्वात् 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 ननैपूर्वात् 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 तत्पुरुषात् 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 अचतुर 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 सङ्गतलवण संगतलवण संगतलवण sharing went off. Is it shared? Yes sir. वटयुध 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 कतरसलसेभ्यः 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 पृथ्व्यादिभ्य पृथ्वादिभ्य पृथ्वादिभ्य एकवारं पृथ्वादिभ्य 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 इमनिज्वा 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 वर्णदृढादिभ्यः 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 श्यैच श्रियञ्च श्रियञ्च suppose you श्यञ्च श्रियञ्च श्रियञ्च तद्भवति गुणवचन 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 ब्राह्मणादिभ्यः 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 कर्मणि च कर्मणि च कर्मणि च धन्यवादाः स्नेह राम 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 महोदय स्तेनात् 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 यन्नलोपश्च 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 सख्युर्यः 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 कपिज्ञात्योर्ढक् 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 पत्यन्त पत्यन्त पत्यन्त
पुरोहितादिभ्यः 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 यक् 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 प्राणभृज्जाति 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 वयोवचन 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 उद्गात्रादि उद्गात्रादिभ्यः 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 ऐ ऐ ऐ हायनान्त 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 युवादिभ्योऽण् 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 इगन्ताच्च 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 लघुपूर्वात् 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 योपधात् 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 गुरूपोत्तमात् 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 उयि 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 द्वन्द्वमनोज्ञादिभ्यः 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 द्वन्द्वमनोज्ञादिभ्यश्च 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 गोत्रचरणात् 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 श्लाघा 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 अत्याकार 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 तदवेतेषु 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 होत्राभ्यश्चः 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 ब्रह्मणस्त्वः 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 प्राक्रीताच्छताच्च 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 सर्वभूमिसप्तनोहि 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 मासात् तस्मै प्रभवति मासात् तस्मै प्रभवति मासात् तस्मै प्रभवति ननं पूर्वात् षोडश ननेन पूर्वात् षोडश ननेन पूर्वात् षोडश इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः पञ्चमाध्याये प्रथमः पादः पञ्चमाध्याये प्रथमः पादः वेरी गुड धन्यवादः धन्यवादाः total 136 sutras. It's a very little bit smaller than the other padas. First pada is relatively easy and smaller also. So we can practice now. I will ask Amogha is there. Amogha. At the end we can take the attendance. So we can practice the first pada. People who can fluently read, please raise your hands and definitely participate. मुक्तिलक्ष्मी भगिनी अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः प्राक्रीताच्छः उगवादिभ्यो यत् कम्बलाच्च संज्ञायां विभाषाहविरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् कलयवमाशतिलवृषब्रह्मणश्च अजाविभ्यान्त्यन् आत्मन् विश्वजन् भोगोत्तरपदात्खः विश्वजन आत्मन् विश्वजन भोगोत्तरपदात्खः
सर्वपुरुषाभ्यान्नढञौ मानवचरकाभ्याङ्खञ् तदर्थं विकृतेः प्रकृतौ चदिरुपधिबलेर्ढञ ऋषभोपानहोर्ण्यः चर्मणोऽन्य तदस्य तदस्मिन् स्यादिति परिखायाढञ प्राग्वतेष्ठञ आर्हादगोपुच्छसङ्ख्यापरिमाणाट्ठक् असमासे निष्कादिभ्यः विंशति लक्ष्मीरामसुब्रह्मण्यम् नमस्ते शताच्च तन्यता वशते संख्याया अधिशतन्ताया कन् वतोरिड्वा विंशतित्रिंशद्भ्यां भिन्नसंज्ञायां कंसाट्टिटन् शूर्पादज्ञन्यतरस्यां शतमानविंशतिकसहस्रवसनादन् अद्यर्धपूर्वद्विगोर्लुगसंज्ञायां विभाषाकार्षापणसहस्राभ्यां द्वित्रिपूर्वानिष्कात् बिस्ताच्च विंशतिकात् खः कार्या ईकन् पणपादमाश शताध्यत् शाणाध्वा द्वित्रिपूर्वादण् च तेन क्रीमत् तस्य निमित्तं तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ गोद्व्यचो संख्या परिमाणाश्वादेर्यत् पुत्राच्च अलं वा पुत्राच्छ पुनः पुत्राच्छ धन्यवाद सुचित्रा भगिनी सर्वभूमिपृथिवीभ्यां मणन्यौ तस्येश्वरः तत्र विदित इति च लोकसर्वलोकाठ्ञि तस्य वापः पात्राच्छन् तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते पूरणार्धाट्ठन् भागाद्यच्च तद्धरति वहत्या वहति भाराद्वंशादिभ्यः वस्नद्रव्याभ्यां ठन् खनौ संभवत्यवहरति पचति आढकाचितपात्रात् कोऽन्यतरस्यां द्विघोष्ठश्च महोदय द्विघोष्ठंश्च कुलिजाल्लुक्खौ च सोऽस्यां शवसन्भृतयः तदस्य परिमाणं संख्याया संज्ञासङ्घसूत्राध्ययनेषु पङ्क्तिविंशतित्रिंशत् 50 वर्गे वा धन्यवाद राजेंद्र राव महोदय नमस्ते सप्तनोञ्छन्दसि त्रिंशच्चत्वारिंशतोर्ब्राह्मणे संज्ञायां डन् तदर्हति त्रिंशच्चत्वारिंशतोर्ब्राह्मणे संज्ञायां डन्
तदर्हति छेदादिभ्यो नित्यं शीर्षच्छेदाद्यच्च दण्डादिभ्यः छन्दसि च पात्राद्घंश्च कडङ्करदक्षिणाच्छ च स्थालीबिलात् यज्ञर्त्विग्भ्यां घखञौ पारायणतुरायणचन्द्रायणं वर्तयति चान्द्रायण It's not Chandrayani. पारायणतुरायण चन्द्रायण वर्तयति Again, can you tell it again? चान्द्रायण ओके पारायणतुरायण चान्द्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पथश्खन् पन्थोणनित्यम् उत्तरपथेनाहृतं च कालात् तेन निर्वृत्तं तमधीष्टो भृतो भूतो भावी मासाद्वयसि यत्खञौ Ramakrishna Guru. नमस्काराः द्विगो मासाद्वयसि यत्खञौ द्विगोर्यप We can start from this first. ओके ओके अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः प्राकृताच्छः उगवादिभ्यो यत् कम्बलाच्च संज्ञायां विभाषाः अपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् खलयवमाशतिल वृषब्राह्मणश्च अजादिभ्यां Brahmanascha. It's not Brahmanascha. खलयवमाशतिल वृषब्रह्मणश्च क्षम्यताम् अजादिभ्यान्ध्यन् आत्मन् विश्वजनभोगोत्तरपदात्खः सर्वपुरुषाभ्यां नढन्यौ मानवचरकाभ्यां खनि तदर्थं विकृतेः प्रकृतौ छदिरूपधिबलेर्ढिन् Chadirupadhi. छदिरूपधिबलेर्ढिन् वृषभोपानहोर्न्यः चर्मणोऽन् तदस्य तदस्मिन् स्यादिति परिखायाढञ् प्राग्वतेष्ठन् अर्हादिगोपुच्छसङ्ख्यापरिमाणाठक् Again, can you repeat? अर्हादगोपुच्छसङ्ख्या आर्हादगोपुच्छ संख्यापरिमाणाठक् असमासे निष्कादिभ्यः धन्यवाद. शताचठन्यतावशते संख्याया रिपीट कैन रिपीट धन्यवाद. नमस्कार गीता कृष्णमूर्ति. हरि ओम महोदय कुतः महोदय एकविंशतितः. एकविंशतिः ह्यः अहं तदेव पठितवती तर्हि प्रतीक्षताम् अहम् आगच्छामि. श्यामला भगिनी. श्यामला भगिनी. श्यामला राजीव. श्यामला राजीव, can you unmute? नमस्ते महोदय. 21. एकनिमिषं. Not able to see the screen. 1 minute. Yeah, I got it. Okay. असमासे निष्कादिभ्यः शताच्चट्ठन्यतावत् शताच्चट्ठन्यतावशते संख्याया अतिशदन्तयाः कन् वतोरिड्वा विंशतित्रिंशद्भ्यां द्वुन्न कंसाट् तिठन्
शूर्पादन्यतरस्यां शतमानविंशतिक शतमानविंशतिकसहस्रवसनादन् अद्यर्धपूर्व दिग्विदो दिग्विगोर् लुगसंज्ञायां अत्यर्थपूर्वद्विकोर्नुगसंज्ञायाम् अर्ध अर्घ्य अर्घ्य अध्यर्थ अद्यर्ध अध्यर्थ अद्यर्ध पूर्व द्विगोर्लुगसंज्ञायां विभाषा कार्षापणसहस्राभ्यां द्वित्रिपूर्वान्निष्कात् बिस्ताच्च विंशतिकात्खः कार्यायिकन् पणपादमाश शताद्यत् शाणाद्वा द्वित्रिपूर्वादञ्च तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ It is not dvayacho, divacho. I understood. Yeah. क्षम्यतां महोदय. It is go divyacho. गोद्व्यचो संख्या परिमाणाश्वादेर यत् गोद्व्यचो संख्या परिमाणाश्वादेर यत् पुत्राच्छ सर्व धन्यवादः. शांति गीता कृष्णमूर्ति हरिदेश गीता कृष्णमूर्ति भगिनी शांति भगिनी. नमस्ते महोदय. सर्वभूमि पृथिवीभ्याम् अनन्यौ तस्येश्वरः तत्र विदित इति च लोक सर्वलोकाट्टैं तस्य वापः पात्रात्स्तन् तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते पूरणार्धार्थन् भागाद्यच्च तद्धरति वहत्यावहति किञ्चित् तद्धरति वहत्यावहति भारात् वंशादिभ्यः वस्नद्रव्याभ्यां कणौ सम्भवत्यवहरति पचति आडकाचितपात्रात् कोण्यतरस्यां द्विगोष्ठंश्च पुलिजाल्लुक्थौ च सोऽस्यांशवस्नभृतयः तदस्य परिमाणं सूत्राध्ययनेषु पंक्ति 20 30 40 50 60 70 80 90 पंचदशतौ वर्गे वा धन्यवादः. गीता भगिनी. अहमस्मि महोदय. कुतः महोदय? 61. श्री गुरुभ्यो नमः. सप्तनोई छन्दसि 30-40 ब्राह्मणे संज्ञायाम् इण् डण् संज्ञायां डण् तद् अर्हति छेदादिभ्यो नित्यं शीर्षच्छेदात्यच्च that is अल्पप्राण शीर्षच्छेदाद्यच्च right दण्डादिभ्यः छन्दसि च पात्राधंश्च sorry महोदय. पात्राधंश्च
पात्राघंश्च, right? पात्राघंश्च kadangara-dakshina-cha. When there are two, that is one Mahaprana followed by an Alpa Prana, it is difficult to pronounce the second one Alpa Prana. Kadangara-dakshina-cha. So I'll have to give a gap and then Stali-bilat यज्ञत्विभ्यां घकञौ पारायणतुरायणचान्द्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पन्थोण नित्यम् उत्तरपथे नाह्युतं हृतं च कालात् तेन निवृत्तं तेन निर्वृत्तं तमधीष्टो भृतो भावी मासाद्वयसि यत्खञ्ञौ द्विगोर्यप् धन्यवादः महोदय। नलिनी संपत्ति। नमस्ते महोदय। नमस्ते। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमपादः प्राकृताच्च उगवादिभ्यो यत् कम्बलाच्च संज्ञायां विभाषाहवीर स्पूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् खलयव माशतिल वृष ब्रह्मणश्च अजाविभ्यां थ्यन् आत्मन् विश्वजन भोगोत्तर तथा पतात्खः सर्वपुरुषाभ्यां नटज्ञौ मानवचरकाभ्यां कै तदर्थं विकृते प्रकृतौ क्षतिरूपति बले धै ऋषभीपानहो न्ययः चर्मणो ञै तदस्य तदस्मिन् स्यादिति परिखायाढै प्राग्वदेष्ठै आहाद अहो पुंच संख्या परिमाणात् ठक् असमासे निष्पादिभ्यः शदश्च तन्यथावशते संख्याया अधिशादन्यताया खन् वतोरिद्वा संख्याया अधिशान्ताया खन् शदन्त्याखन् अस्तु वा? धन्यवादः। महोदय नमस्कारः। नमस्कारः महोदय नमस्कारः। फ्रॉम 21 सर। शताचटन्यता वसते संख्याया अतिशदन्ताया कन् वतोरिड्वा विंशतित्रिंशद्भ्यां ड्वन्न संज्ञायां कंसाटिटन् सोर्पादयन्यतरस्यां शतमानविंशतिक सहस्रवसनादन् अध्वर्ध
द्विगोर्लुग विभाषाकार्षापणसहस्राभ्याम् द्वित्रिपूर्वान्निष्कात् विंशतिकात्कः कार्याय Vistarcha, you missed one sutra. सर विंशतिकात्कः विस्ताश्च विंशतिकात्कः कार्यायैकन् पणपादमाशशताद्यत् शनाद्वा Shanadva. शाणाद्वा द्वित्रिपूर्वादञ्च तेन कृतं तस्य निमित्तं संयोगोत्पातौ गोध्यचो संख्यापरिमाणाश्वादेर्यत् पुत्राच्च च धन्यवादः. नमस्कारः हेमा भगिनी. हेमा इरवस्ति. नमस्कार. सर्वभूमि पृथिवीभ्यामाणनौ तस्येश्वरः तत्र विदित इति च लोक सर्वलोकाट्टन् तस्य वापः पात्रात् टन् तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते पूरणार्धाट्टन् भागाद्यच्च तद्गरति वहत्या वहति भाराद्वंसादिभ्यः वस्नद्रव्याभ्यां तन्कनौ संभवत्यवहरति पचति आडकाचितपात्रात् कोन्यतरस्यां द्विगोष्ठंश्च कुलिजाल्लुककौ च तोस्यां च वस्नभुटयः तदस्य परिमाणं संख्यायाः संज्ञासङ्गसूत्राध्ययनेषु पङ्क्तिविंशति त्रिंशति चत्वारिंशत् पञ्चाशत् षष्टि सप्तत्यशीति 90 पञ्चदशतौ वर्गे वा संपूर्णं भगिनी. धन्यवादः भगिनी. हेमा भगिनी अलं हेमा भगिनी अलं संपूर्णं शब्दनों छन्दसि त्रिंशत् चत्वारिंशत् ब्रह्मणे संज्ञायां टन् तत् अर्हति महोदय ब्राह्मणे ने संज्ञायां टन् तत् अर्हति महोदय टन् तत् अर्हति चेदादिभ्यो नित्यं शीर्षच्छेदाद्यच्च दण्डादिभ्यः छन्दसि च पात्रात् तंश्च कटङ्कर महोदय पात्रात् दंश्च कटङ्कर दक्षिणाच्च संपूर्णं भगिनी. Just a second. So if there is a circle here, then it is dha. Oh. If it is joint like this, then it is dha. Not clear, Mahodaya. Okay. Patrat damscha Sampurnam Bhagini. Wait a second. Just listen to me first. So if there is dha, there would be a circle here, and this will not be joined here. If you see, there is a clear gap. If it is gha, then it will be joined here. In this region, it will be joined. Astu. Here, if you see, it is joined. And there is no circle also. So this is gha, not dha. Astu. Patrat tamscha katankara dakshinachcha stali bilat yagnat
यज्ञर्त विज्ञां खख नौ पारा घ नौ पारायण तुरायण चान्त्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पदश्कन् पन्तो न नित्यम् उत्तरपदेनाहृतं च कालात् तेन निवृत्तं तं तेन निर्वृत्तं तमदीष्टो वृथो भूतो भावी मासात् वयसि यत् खञौ द्विगोर्यं द्विगोर्यप् षण्मास धन्यवादः अद्यैव अहं पठति महोदय न अन्म्यूट् कृतवती महोदय टुडे ओन्ली ऐ कैन एबल टू डू दैट धन्यवादः अनुराधा भगिनी राम राम नमस्कार आचार्य नमस्ते अथ पाणिनीय सूत्रपाठे पंचमाध्याये प्रथमः पादः प्राक्रीताच्छः उगवादिभ्यो यत् कम्बलाच्च संज्ञायां विभाषा हविरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् खलयवमाशतिल वृषब्रह्मणश्च अजाविभ्यां थ्यन् आत्मन् विश्वजनभोगोत्तरपदात् खः सर्वपुरुषाभ्यां नढयौ मानवचरकाभ्यां खै तदर्थं विकृतेः प्रकृतौ छदिरूपधिबलेर्ढै छदिरूपधिबलेर्ढै वृषभोपानहोर्न्यः चर्मणोऽन्य तदस्य तदस्मिन् स्यादिति परिखायाढै प्राग्वतेष्ठै आर्हादगोपुच्छ संख्या परिमाणाठक् असमासे निष्कादिभ्यः शताच्च ठन् धन्यवादः आचार्य त्रिपुरा सुंदरी हरि ओम महोदय संज्ञाया अतिशधन्ताया खन् वतोरिड्वा विंशति त्रिंशद्भ्या डुवन्नु संज्ञायां कसाटिठन् डुवन्न संज्ञायां कंसाटिठन् शूर्पाधनन्यतरस्यां शतमानविंशतिकसहस्रवसनाधन् वसनादन् शतमानविंशतिकसहस्रवसनादन् अध्यर्धपूर्वधिगोर्लुग् संज्ञायां लुगसंज्ञायाम् अध्यर्धपूर्वधिगोर्लुगसंज्ञायां विभाषाकाशपन सहस्राभ्यां द्वित्रिपूर्वान्निष्कात् विस्ताच्च विंशतिकात्खः कार्या ईकन् पनपादमाशशताद्यत् शानाद्वा द्वित्रिपूर्वादञ्च तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ घोद्व्यथो संख्या परिमाणाश्वादेर्यत् पुत्राच्च च सर्वभूमि धन्यवादः महोदय इदानीम् नामानि आह्वयामि
Now I will call out the names. एकनिमिषम् आं मह्यं मम समीपे आनयतु. के सत्यमूर्ति. नमस्ते महोदय. नमस्ते. राम राम. अनसूया. अनसूया. अनुराधा सिंह. नमस्कार आचार्य. राम राम. अनुराजा, अर्चना शेखर, अर्पित, अरुण कुमार तंगवेल. नमस्ते महोदय, क्षम्यताम्, अहमस्मि. अनसूया नागराज. अस्तु. लावण्य नास्ति. बालसुब्रह्मण्यम एमपी नास्ति. बालसुब्रह्मण्यम अस्ति वा? नास्ति. फर्स्ट क्लास ओनली ही केम. भरणेश्वरी के. नमस्ते महोदय. भाग्यलक्ष्मी. राम राम आचार्य. भारती जी. नमस्कारः महोदय. भाविनी. Bhavini not there. Binay Biplab not there. Biswajit. Only first day he came. Chitra Srikant. महोदय. Devavrata Parthasarathi. राम राम महोदय. Ram Ram Ram. Dr. Soumya Prashant. हरि ओम महोदय. Ram Ram. Durga Gopala Krishna Chitta not there. Ekta Patak not there. Anne Mary not there. First class she came. Geeta Krishnamurthy. हरि ओम महोदय, अहम् अस्मि अत्र. Gilles Mahodaya. Ram Ram. हरि ओम. Hari Lakshmi BT. She is not there. Harsha, Hemalata, Hemavati, Hiranmayi. Anybody there? No. Indu, Iluya Ustimenko. Not there. Jawahar Chaudhary. Not there. Jawahar Kannan. Jawahar Kannan Mahodaya. Not there. Jia Prakash, Kala Srinivasan, Kiranmayi, Krishna Mandal. What happened to Krishna Mandal? Lakshmi Ram Subramanian. आं महोदय अस्मि. अस्तु अस्तु. राम. ललिता नरसिंहन अस्ति. लंका सूर्यकांत. नमस्ते महोदय. नमस्ते. ML गुप्ता. मानस दे. స్నానం చేస్తాను. స్నానం గడి బొమ్మ వస్తుంది. Manasvi Sharma, Mandeep Singh, Maruti not there. Muttulakshmi Srinivasan. राम राम आचार्य. Nagashri Nalini Sampath. नमस्ते महोदय, अस्मि महोदय. नमस्ते. Ram Ram. हाँ, Nalini Srinivasan not there. Narasimhan Mahodaya. Narasimhan Srinivasan. Adiyan. Ram Ram. Nayana Bhagini Astiva. Not there. Nitya Sharma, Johnson, Parthasarathi, Pooja, Poongudi Hariharan. Poongudi Hariharan not there. Purni, Pradeep, Pradyumna not there. Pragati Hegade. Pragati Hegade. अस्मि. Pratibha Ramesh not there. Pratyabhigya Anuttara not there. Paravash Mishra there. Pushpalata Sridhar not there. Pushparaj Singh not there. Tripura Sundari Bhagini. अस्मि महोदय. Ram Ram.
राम राम महोदय। राजधानी शेषाद्रि, राघवेंद्र, रघु यस, राजश्री बिडे, राजेंद्र गवले, रकी हल्दार, Ralamellu, till here nobody is there. Ramakrishna Shastri. अहमस्मि भोः। Ram. Ramakrishna Iyer, not there. Rashi Bagini, not there. Ravi Mahodaya, not there. Rekha Astiva, Rekha Nasti. Shimada Jayanti, Venkatraman. Yes, Venkatraman is there. Same Mahodaya. Akila Bagini is there. Sagar Hegade is there. Sagar Hegade. Yes. Namaste, sir. Namaste. Then Sagar Mishra, Shakti, Samiksha Puranik, not there. Then we have Sampurnam Bhagini. Namaste Magodaya. Ram Ram. Sandala. Today only I can unmute kartum shakyade Magodaya. Shamyadam. Sandala Padmavati. Ram Ram Mahodaya. Shankari Ramesh, Sapna Arundhati, Sharda Gopalan. Ram Ram Mahodaya. Ram. Without her, Vyoma classes will not happen. Saraja Bhagini. Shanti Rajgopalan. Namaste, Mahodaya. Saraja. Mahodaya, I couldn't join since yesterday. This link was not working, that Sanskrit home one. So somebody shared Zoom directing, then only I could join. Okay. Sharda Devi. Asmi Mahodaya. Shiksha Sharma, Sheetal Shah. Asmi Mahodaya. Shlok Upadhyay, Shravani, Srinidhi C. Kamala Rajiv. Namaste Mahodaya. Sham Subramanian, not there. Shailaja Venkatraman. Hari Om Mahodaya. Siddhi Kulkarni, Shivakumar, Ayadurai, Shivaranjani, Krishnamani, SN, Sneha Burla, Asti, Sonia Almada, Asti, Soumya CS, Astiva, Soumya CS. Ram Ram Mahodaya. Ram. Soumya R. Srikriti Narayana. Yesterday also they didn't attend. Sri Vidya Balakrishnan is there. Sri Vidya R. Srinivasa Rao Sampath Kumaran, Srinivasan BN, Sri Ranjani Mohan Raman. Hari Om sir. Hari Om. Subba Lakshmi. Lakshmi is there. Subba Rao Bhamidi. Hari Om sir. Namaskaram. Subba Rao Bhamidi. Yes, Suchitra Subba Rao is Bhamidi. there. Yes, Asmi. Subba Rao Bhamidi. Ram Mahodaya. Suchitra. Sujata. Namaste Mahodaya. Sujata Hebbar. I just Sujata Bagini, I want to see your face. Just. Sir, Subba Rao Bhamidi Asmi sir. Yes, I have marked it, sir. Yes, sir. Sujata Hebbar. Yes. Namaste Mahodaya. I got you. Next, Suchitra, Sujata Bhavat. Sunita Hegde, Sushila Subramaniam, Namaskaram. Swaminatha Sitarama Sharma, not there. Swami Swasti Devarshi Tejas. Namaste, Swasti Devarshi. Swasti Devarshi Kutra Asti Bhavati. Can you? Namaste. Ekansham, can you show your camera? Yeah, camera is on, sir. Camera is on. Okay. Dhanyavadaha, Ram. Tejas Thia Umavadhani, Uma Maheshwara Rao. Umavadhani Ram Ram. Umavadhani Ram. Camera ekvaram darshayetu krupaya. Ram Bhagini. Ram. Sometimes I would have known your face and voice, but I want to associate the name with the face. That is why I am asking you. Don't mistake me. Vanaja Yasa. Namaskaram Mahodaya. Namaskaraha. Let this come. Venkatraman Mahodaya. Another Venkatraman. Venkatraman Shivasubramaniam. Yes. Venkatraman. Ram Mahodaya. Yes. Another Venkatraman is there. One more Venkatraman is. This is the third Venkatraman I am calling.
Vihan Puranik, Vimala, Vinay, Vishwanatha Iyer. नमस्ते महोदय जीवी अय्यर महोदय एकवारं द्रष्टुमिच्छामि भवन्तम् क्लेशः अस्ति चेत् एवं वा अहं तत्र ल्याप्टाप् परिष्करोमि अग्रिमपर्याये दर्शयतु आमामाम् यलावती हेमा चौधरी नमस्कारं महोदय नमस्ते यमुना भगिनी नमस्ते ओके धन्यवादाः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु. See, at least we all know our friends who are learning Ashtadhyayi with us. And Yes, I sir. get to know all of you. Still, I am not familiar with everybody's face and name. I am still looking at the sheet, name and this one. Please pardon me. I will get to know all of you in next धन्यवादः महोदय राम राम नमस्कारः महोदय. ಧನ್ಯವಾದ ಮಹೋದಯ ರಾಮ್ ರಾಮ್